आप सभी मित्रों को नवरात्रि की हार्दिक शुभकामनाएं व जय माता दी आइए मित्रों आज हम नवदुर्गा स्त्रोत्र का पाठ करने जा रहे हैं इस स्त्रोत्र का पाठ करने से हमारे घर में सुख शांति ऐश्वर्य वैभव की प्राप्ति होती है तो आइए नवरात्रि के इस पावन अवसर में हम सभी लोग इस पावन पाठ का वाचन करें वन्दे वाञ्चितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधराम् शैलपुत्री यसस्विनी दधानाकरपद्माभ्याम् क्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनोत्तमा पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टे दिवे श्रुता रुधिरा रुधिरालुप्तमेव च दधानाहस्तपद्माभ्यां कूष्माण्डा सुवदास्तु मे सिंहासनगता नित्यं पद्माश्रितकरद्वया सुवदास्तु सदा देवी स्कन्दमाताय सस्विनी चन्द्रहासोज्ज्वलकरा सार्दूलावरवाहना कात्यायनी सुवं दद्या देवे दानवघातिनी एकवेणी जपाकर्णा पूरा नगनाखरा स्थिता लम्बोष्टीकर्णि काकर्णी तैलभ्यक्तशरीरिणी वामपादोल्लसल्लोहा लताकण्टकभूषणा वरधनमूर्धध्वजाकृष्णा कालरात्रिर्भयङ्करी श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेवप्रमोददा सिद्धगन्धर्वयक्षाद्येव रसुरैरमरैरपि सेव्यमाना सदा भूयात् सिद्धिदायिनी सिद्धिदा वन्देवाञ्चितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यसस्विनीं दधानाकरपद्माभ्यां क्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनोत्तमा पिण्डजप्रवरारुढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यम् चन्द्रघण्टे दिवे श्रुता सुरा सम्पूर्णकलशम् रुधिरालुप्तमेव च दधानाहस्तपद्माभ्याम् कोष्माण्डा सुवदास्तु मे सिंहासनगता नित्यं पद्माश्रितकरद्वया सुगदास्तु सदा देवी स्कन्दमाता यस्विनी चन्द्रहासोज्वलकरा शार्दूलावरवाहना कात्यायनी सुवं दद्या देवेदानवघातिनी एकवेणी जपाकर्णा पूरा नगनाखरा स्थिता लम्बोष्टिकर्णिकाकर्णी तैलभ्यक्तशरीरिणी वामपादोल्लसल्लोहा लताकण्टकभूषणा वरधनमूर्धध्वजाकृष्णा कालरात्रिर्भयङ्करी श्वेते वृष्यसमारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं महादेव प्रमोददा रमरे रसुरैरमरैरपि सेव्यमाना सदा भूयात् सिद्धिदा, सिद्धिदा वन्दे वाञ्चितलाभाय चन्द्रार्धकृतशेखरा शूलधराम् शूलधरां शैलपुत्रीयसस्विनी दधानाकरपद्माभ्यां क्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनोत्तमा पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टे दिवे श्रुता सुरासम्पूर्णकलशम् रुधिरालुप्तमेव च दधानाहस्तपदमाभ्यां कूष्माण्डा सुवदास्तु मे सिंहासनगता नित्यं पद्माश्रितकरद्वया सुगदास्तु सदा देवी स्कन्दमाताय सविनी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी सुवं दद्या दानवघातिनी एकवेणी जपाकर्णा पुरा नगनाखरा स्थिता लम्बोष्टिकर्णिकाकर्णि तैलभ्यक्तशरीरिणी वामपादोल्लसल्लोहा लताकण्टकभूषणा वरधनमूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी सुवं दद्यान् महादेव प्रमोददा सिद्धगन्धर्वयक्षादे रसुरे रपी सेव्यमाना सदा भूयात् सिद्दिदासिद्दिदायिनी वन्देवाञ्चितलाभाय चन्द्रार्धकृतशेखरां वृषारुढां शूलधरां शैलपुत्री यशस्विनी दधानाकरपद्माभ्यां क्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनोत्तमा पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यम् चन्द्रघण्टे दिवे श्रुता सुरासम्पूर्णकलशम् रुधिरालुप्तमेव च दधानाहस्तपद्माभ्यां सुवदास्तु मे सिंहासनगता नित्यं पदमाश्रितकरद्वया सुगदास्तु सदा देवी स्कन्दमाताय सस्विनी चन्द्रहासोज्ज्वलकरा सार्दूलावरवाहना कात्यायनी सुवं दद्या देवी दानवघातिनी एकवेणी जपाकर्णा पुरा नगनाखरा स्थिता लम्बोष्टिकर्णिकाकर्णी शरीरिणी वामपादोल्लसल्लोहा लताकण्टकभूषणा वरधनमूर्धध्वजाकृष्णा कालरात्रिर्भयङ्करी श्वेते महादेव श्वेताम्बरधरा शुचिः गंधर्व दद्यान् रसुरे रमरे रपी सेव्यमाना सदा भूयात् सिद्धिदा सिद्धिदायिनी वन्दे वन्देवाञ्चितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधराम् शैलपुत्री यसस्विनी दधानाकरपद्माभ्यां क्षमालाकमण्डल देवी प्रसीदतु मयि ब्रह्मचारिण्यनोत्तमा पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टे दिवे श्रुता सुरासम्पूर्णकलशम् रुधिरालुप् त्वमेव च दधानाहस्तपद्माभ्यां कूष्माण्डा सुवदास्तु मे सिंहासनगता नित्यं पद्माश्रितकरद्वया सुवदास्तु सदा देवी स्कन्दमाता यस्विनी चन्द्रहासोज्ज्वलकरा सार्दूलावरवाहना कात्यायनी सुवं दद्या देवे दानवघातिनी एकवेणी जपाकर्णा पूरा नगनाखरा स्थिता लम्बोष्टीकर्णिकाकर्णी लभ्यक्तशरीरिणी वामपादोल्लसल्लोहा लताकण्टकभूषणा वरधनमूर्ध ध्वजाकृष्णा कालरात्रिर्भयङ्करी श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः

चन्द्रार्धकृतशेखराम् वृषारुढां शूलधरां शैलपुत्रीयसस्विनी दधानाकरपद्माभ्यां क्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनोत्तमा पिण्डजप्रवरारुढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टे दिवे श्रुता सुरासम्पूर्णकलशं रुधिरालुप्तमेव च कूष्माण्डा सुभदास्तु मे सिंहासनगता नित्यं पद्माश्रितकरद्वया सुभदास्तु सदा देवी स्कन्दमाता यस्विनी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी सुवं दद्या दानवघातिनी एकवेणी जपाकर्णा पुरा नगनाखरा स्थिता लम्बोष्टिकर्णिकाकर्णी तैलभ्यक्तशरीरिणी वामपादोल्लसल्लोहा लताकण्टकभूषणा वरधनमूर्धध्वजाकृष्णा कालरात्रिर्भयङ्करी श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा रसुरे रमरे रसुरैरमरैरपि सेव्यमाना सदा भूयात् सिद्धिदा सिद्धिदा वन्दे वन्देवाञ्चितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधराम् शैलपुत्रीयसस्विनी दधानाकरपद्माभ्यां क्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनोत्तमा पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैरियुता प्रसादं तनुते मह्यं चन्द्रघण्टे दिवे श्रुता सुरासम्पूर्णकलशं रुधिरालुप्तमेव च दधानाहस्तपदमाभ्यां सुवदास्तु मे सिंहासनगता नित्यम् पद्माश्रितकरद्वया सुगदास्तु सदा देवी स्कन्दमाताय सस्विनी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी सुवं दद्या देवी दानवघातिनी एकवेणी जपाकर्णा पूरा नगनाखरास्थिता लम्बोष्टिकर्णिकाकर्णी तैलभ्यक्तशरीरिणी वामपादोल्लसल्लोहा लताकण्टकभूषणा कृष्णा कालरात्रिर्भयंकरी श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा रमरे रसुरैरमरैरपि सेव्यमाना सदा भूयात् सिद्दिदासिद्दिदायिनी वन्देवाञ्चितलाभाय चन्द्रार्धकृतशेखरां वृषारुढां शूलधरां शैलपुत्री यशस्विनी धानाकरपदमाभ्यां क्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनोत्तमा पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यम् चन्द्रघण्टे दिवे श्रुता सुरा रुधिरा रुधिरालुप्तमेव च दधाना कूष्माण्डा सुवदास्तु मे सिंहासनगता नित्यं पद्माश्रितकरद्वया सुगदास्तु सदा देवी स्कन्दमाताय सस्विनी चन्द्रहासोज्ज्वलकरा सार्दूलावरवाहना कात्यायनी सुवं दद्या देवे दानवघातिनी एकवेणी जपाकर्णा पूरा नगनाखरा स्थिता लम्बोष्टिकर्णिकाकर्णी तैलभ्यक्तशरीरिणी वामपादोल्लसल्लोहा लताकण्टकभूषणा वरधनमूर्धध्वजाकृष्णा कालरात्रिर्भयङ्करी श्वेते वृषेसमारूढा श्वेताम्बरधरा शुचिः महागौरी सुवं दद्यान् रसुरे रमरे रपी सेव्यमाना सदा भूयात् सिद्धिदा सिद्धिदायिनी